श्रीगुरुभ्यो नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्त आचार्यवर्यो मे सन्निधत्तां सदा हृदि। विगतभागे किष्किन्धाकाण्डः समाप्तिं गतः। सुन्दरकाण्डस्यापि आरम्भो जातः। तत्र सुन्दरकाण्डे कति सर्गाः सन्ति। सर्गाणां पारायणक्रमः कश्चन विशेषः सप्तसर्गीपारायणक्रमः इति वर्तते। तत्र संख्यानाम् अन्वयः पारायणक्रमश्च कथं सर्गाणां संख्यया सह अनुगच्छति इत्यस्मिन् विषये अस्माकं चर्चा जाता। वस्तुतस्तु सुन्दरकाण्डे एतादृशचमत्कारितविषयाः अनेके सन्ति। तथापि आदौ रघुवीरगद्यस्था पङ्क्तिं दृष्ट्वा तत्र पदशः अर्थः कः इति वीक्ष्य तात्पर्यादिकं ज्ञात्वा अग्रे काण्डेऽस्मिन् विशेषांशाः के, मुख्यघट्टाः के इत्यस्मिन् विषये चर्च्यते। रघुवीरगद्यस्था पङ्क्तिः सुन्दरकाण्डमधिकृत्य एषा वर्तते। अपार पारावार परिघापरिवृत परपुर दव दहन जवन पवन भव कपिवर परिष्वङ्गभावित सर्वस्वदान। एका एव पङ्क्तिः सम्पूर्णं सुन्दरकाण्डम् अत्र उक्तप्रायम्। इतोप्यग्रे रघुवीरगद्ये युद्धकाण्डस्यैव प्रसक्तिः। भवतु अत्र पदशः अर्थं पश्यामः। अपारः अपारः नाम परतीररहितः। एको तीरः अत्र दृश्यते, अन्यः अपरः तीरः न दृश्यते। तद्वत् अत्यन्त बृहद्वर्तते इत्यस्मिन् अर्थे अपारः। पारावारः पारावारः नाम समुद्रः। समुद्रो अब्धि कूपार पारावारः इत्यमरः। समुद्रस्य पर्यायवाची शब्दः अयं पारावारः इति। परिघा परिघा नाम दुर्गवेष्टनम् इत्यर्थः। अर्थात् दुर्गं राजभवनं वा यत्किञ्चित् वर्तते, दुर्गं नाम दुष्करेण गन्तुं योग्यम् इत्यर्थः। तत्र प्रवेशः अत्यन्तसुलभो न भवति। तथैव निर्मातव्यं राजभवनादिकम्। एवम् अत्रापि श्रीलङ्का अथवा लङ्कानगरी या वर्तते, सा च लङ्कानगरी अत्यन्तपरिघैः, परिघा नाम कश्चन जलाशयः, नगरं परितः वा राजभवनादिकं परितः यः जलाशयः निर्मीयते तत्र मकराणामपि निवेशः क्रियते। यथा रात्रौ यदि कश्चन नगरप्रवेशं प्राप्तुम् इच्छति चेत् तत्र जलाशयं तीर्त्वा आगन्तव्यं। तत्र मार्गः तथा सुलभो न भवति। एवं दुर्गवेष्टनं यद्भवति तस्य नाम परिघा इति। परिघा परिवृत आवेष्टित, परिघया जलाशयेन आवेष्टितः वर्तते। का अत्र लङ्कानगरी। परपुरं परस्य पुरं शत्रोः नगरम् इति भावः। परपुरं दवदहन। दव इति शब्दस्य वनम् अरण्यमित्यर्थः। दवदहन अर्थात् लङ्कानगरी दह्यते अन्ते, अर्थात् सुन्दरकाण्डान्ते हनुमतः पुनरागमनावसरे। दवदहन जवनः शीघ्रगामी इत्यर्थः। पवनभव, पवनः वायुः, तस्य पुत्रः पवनभवः वायुपुत्रः हनुमान्। कपिवरः वानरश्रेष्ठः। परिष्वङ्गेण, परिष्वङ्गः आश्लेषणेन भावितम् अभिसंहितं। सर्वस्वदान, सर्वस्वं, सर्वं यत् स्वं वर्तते तत्सर्वं प्रदत्तवान् येन सः
तस्य सम्बुद्धिः। आहत्य तात्पर्यमित्थं वक्तुं शक्यते, परतीररहितेन समुद्रेण आविष्टं शत्रुनगरं लङ्कां गत्वा तां नगरीं दग्ध्वा शीघ्रगत्या पुनरागतः वानरश्रेष्ठः तं वानरश्रेष्ठम् आलिङ्ग्य तस्मै स्वसर्वस्वं दत्तवान् यः सः श्रीरामः इत्यर्थः। सुन्दरकाण्डविषये कश्चन चाटुरपि अत्यन्तप्रसिद्धः। पञ्चसु एकेन सृष्टः पटुतरचरितः कोऽपि पञ्चस्वथैकं तीर्त्वा गन्तुं व्यवसन्न कुरुत सरणीं पञ्चके सोऽयमेकम्। पञ्चस्वेकेन सृष्टां प्रमुदितहृदयो वीक्ष्य पञ्चस्वथैकं प्रक्षेप्सीच्छत्रुपुर्यां त्वदिदं बुधाः स्पष्टवाचा गृह्णन्तु। को अर्थः इत्युक्ते, पञ्चसु एकेन सृष्टः पटुतरचरितः कोऽपि। पञ्चसु अर्थात् अत्र पञ्च इति बहुवारं पञ्चशब्दः प्रयुक्तः। अत्र पञ्चशब्देन पृथिव्यप्तेजो वायु आकाश इति पञ्चभूतानि ग्राह्यानि भवन्ति। अर्थात् पृथिवी, अप्, तेजः, वायुः, आकाशः इति पञ्चभूतानि यानि सन्ति तेषामेव उल्लेखः। पञ्चसु एकेन सृष्टः, पञ्चसु एकेन सृष्टः, पञ्चसु एकः वायुः, वायुपुत्रः अयं हनुमान्। अतः पञ्चसु एकेन सृष्टः पटुतरचरितः, अत्यन्तपटुः वर्तते तस्य चरितम्। एवं पटुतरचरितः कोऽपि पञ्चस्वथैकं तीर्त्वा, पञ्चसु अथ एकं जलं, पृथिवी, आपः, वायुः उक्तः पूर्वतनवचने, पञ्चसु एकेन सृष्टः इत्यत्र। अत्र अधुना पञ्चस्वथैकं तीर्त्वा, पञ्चसु पुनः पञ्चभूतेषु एकं तीर्त्वा, एकं जलं सागरं तीर्त्वा गन्तुं व्यवसन्न कुरुत सरणीं पञ्चके सोऽयमेकम्। अर्थात् आकाशमार्गेण, आकाशः अपि पञ्चसु पञ्चभूतेषु गण्यते। एवं गन्तुं व्यवसन्न कुरुत सरणीं, तत्रैव आकाशे मार्गं रचयित्वा जलं तीर्त्वा च एवमनेन पञ्चभूतेषु वायुः, आपः अर्थात् जलम्, एवञ्च आकाशः इति भूतत्रयमुक्तम्। अग्रे पञ्चसु एकेन सृष्टां, पञ्चसु एकेन सृष्टां भूमिः, भूमेः पुत्री सीता, पञ्चसु एकेन सृष्टां तया सृष्टां सीतां प्रमुदितहृदयो वीक्ष्य, प्रमुदितहृदयः सन् वीक्ष्य दृष्ट्वा, भवतु पञ्चसु इति पञ्चभूतेषु भूतचतुष्टयमुक्तं। पञ्चमं भूतम् अग्निर्वर्तते, तेन किं वा कार्यम् इति विचिन्त्य पञ्चसु अथैकं प्रक्षेप्सीच्छत्रुपुर्यां, पञ्चसु अथैकम् अग्निः, तस्य प्रक्षेपणं शत्रुपुर्यां कृतं। त्वदिदं बुधाः स्पष्टवाचा गृह्णन्तु इति अयं कश्चन चाटुः सुन्दरकाण्डविषये। आपादतः सुन्दरकाण्डे मुख्यघट्टाः इति 10 घट्टाः वक्तुं शक्यते। तत्र यथा पूर्वमप्युक्तं सुन्दरकाण्डः आहत्य 68 सर्गयुक्तः मूलरामायणे तु, किन्तु तत्र विशिष्य सुन्दरकाण्डस्य संक्षेपः सुन्दरकाण्डे एव हनूमतः वचसा अस्माभिः प्राप्तुं शक्यते। लङ्कानगरपुनरागमनानन्तरं सः दृष्टासीतेति वक्ति, तदानीं जाम्बवतः अनुरोधेन सर्वं यद्घटितं तस्य महेन्द्रगिरिपर्वतशिखरात् उड्डयनं यदा कृतं तस्मादारभ्य पुनरागमनपर्यन्तं यत्
प्रवृत्तं तत्सर्वं स्वयं हनुमान् कथयति वानरसेनां प्रति। तत्र संक्षेपः अस्माभिः द्रष्टुं शक्यते। तस्मात् सर्गात् केचन अंशाः अत्र प्रस्तूयन्ते। वस्तुतः मुख्यघट्टाः इति परिशीलयामश्चेत् हनूमतः सागरोल्लङ्घनं, लङ्कानगरप्रवेशः, सीतायाः अन्वेषणम् इति द्वितीयः घट्टः। तृतीयस्तावत् रावणभर्त्सनं, चतुर्थः त्रिजटास्वप्नः, पञ्चमः आञ्जनेयजानक्योः संवादः, षष्ठः अङ्गुलीयकप्रदानं, सप्तमः वननाशः राक्षससंहारः, अष्टमः इन्द्रजितः ब्रह्मास्त्रप्रयोगः, नवमः हनूमतः दौत्यं, दशमः लङ्कादहनम् इति। एतेषां मुख्यांशानां विवरणं 58तमसर्गे स्वयं हनूमतः वचनात् अस्माभिः ज्ञातुं शक्यते। तत्रादौ हनूमतः सागरोल्लङ्घनम् इति प्रथमः घट्टः। तत्र हनूमान् स्वस्य कथनम् एवम् आरभते। प्रत्यक्षमेव भवतां महेन्द्राग्रात् खमाप्लुतः उदतेर्दक्षिणां पारं काङ्क्षमाणः समाहितः। 58तमसर्गे सप्तमः श्लोकः अयम्। एतस्मात् स्वस्य कथनम् आरभते हनुमान्। उदतेः दक्षिणपारं प्राप्तुं काङ्क्षमाणः सन् आम् एतस्मात् महेन्द्रपर्वताग्रात् खम् आप्लुतः इत्ययमंशः भवतां सुविदितमेव इति कथनस्य तात्पर्यं। प्रत्यक्षमेव भवतां, भवन्तः सर्वे जानन्त्येव। ततः परं किं जातम् इत्येव प्रत्येकं घट्टं वर्णयति हनुमान्। कार्यसिद्धौ विघ्नाः त्रिविधाः भवन्ति इत्युच्यन्ते। सात्विकविघ्नः, राजसविघ्नः, तामसविघ्नश्चेति। तत्र विघ्नत्रयस्य त्रिविधाः विघ्नाः ये वर्तन्ते, प्रत्येकं विघ्नस्य एकमुदाहरणम् अस्माभिः अत्र द्रष्टुं शक्यते। आदौ तु मैनाकः इति कश्चन पर्वतः। सः वायोः मित्रं, समुद्रे तस्य वासः। एवं समुद्रे विद्यमानः अयं मैनाकः आकाशे डयमानं स्वस्य मित्रस्य अर्थात् वायोः पुत्रं हनूमन्तं दृष्ट्वा अत्यन्तहृष्टः। गच्छन्तं हनूमन्तं निरुध्य स्वस्य कथनम् आरभते मैनाकः। पितृव्यं चापि मां विद्धि सखायं मातरिश्वनः मैनाकमिति विख्यातं निवसन्तं महोदधौ निवसन्तं मां मैनाकमिति विद्धि जानातु इति कथयति। सोऽपि मैनाकः कीदृशः? मातरिश्वानः, वायोः सखा। अयं सखा कस्य? हनूमतः पितुः। एवम् आत्मनः परिचयं दत्वा कथं मम सख्यं वायुना सह जातम् इत्यपि वर्णयति। अयं विघ्नः सात्विकरूपः, अर्थात् मैनाकः स्वपितुः मित्रं वर्तते, स्वेन सह वार्तालापं कर्तुम् इच्छति इति जानन्नपि हनूमान् तस्य निवारणमेव वस्तुतः कृत्वा अग्रे सरति। यतोहि अत्र समयो नास्ति, कार्यातिपातः वर्तते। अग्रे गन्तव्यं, लङ्का प्राप्तव्या, सीता अन्वेष्टव्या, पुनरागन्तव्यं, किष्किन्धां प्रति गत्वा रामं प्रति सीतायाः क्षेमविषयः वक्तव्यः। एतावत् सर्वं मासकाले 30 दिनेषु साधितव्यम् इत्युक्तौ तत्र कार्यातिपातः वर्तते, समयाभावश्च वर्तते। अतः अत्र मैनाकस्य आतिथ्यं स्वीकर्तुम् अस्य समयो नास्ति। एवं मैनाकमेव वदति हनुमान्। एवं रामकार्यार्थं प्रस्थितोऽहम्, अधुना समयो नास्ति, कदाचित् अन्यस्मिन् समये भवता सह वार्तालापं करिष्ये इति तं निवार्य
अग्रे सरति आञ्जनेयः। किञ्चित् दूरं गत्वा तत्र पश्यति नागमाता इति काचित् सुरसा वर्तते, समुद्रे एव। सा हनुमता सह स्पर्धां कर्तुम् इच्छति स्म। तस्याः परिचयं प्रदास्यन् हनुमान् कथयति, ततः पश्याम्यहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं माम् अभाषत, मां प्रति सा वचनम् अभाषत। किमिति? मम भक्ष्यः प्रतिष्ठस्त्वम् अमरैर्हरिसत्तमा, अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे, त्वं मदर्थं विहितः। अयं मम वरः वर्तते, अमरैः प्रदत्तम् इदं, यत् अस्मिन् मार्गे यदि कश्चन गच्छति तं भक्षयितुमहम् अर्हामि इति कथयति। तां प्रति अपि यथा मैनाकं प्रति पूर्वं हनुमता सर्वापि कथा श्राविता, तद्वत् अत्रापि स्वकथनम् आरभते हनुमान्। सर्वं श्रुत्वापि तमेवमेव परित्यक्तुं नागमाता न सिद्धा भवति। एवमुक्ता मया सा तु सरसा कामरूपिणी, अब्रवीन्नातिवर्तेत कश्चिदेशवरो मम, अतिवर्तयितुं न शक्नोति भवान्। अयं मम वरः वर्तते, यत् अत्र यदि कश्चन आगच्छेत् तं भक्षयितुम् अर्हामि इति, अहं तदनुसृत्यैव प्रवर्तयिष्यामि इति हनुमन्तं भक्षितुम् आगच्छति सा। हनुमान् पूर्वमेव बृहदाकारः वर्तते। तदाकार अनुरूपं मुखम् उद्घाट्य हनुमन्तं कबलीकर्तुम् आगच्छति नागमाता। तद्दृष्ट्वा हनुमान् इतोपि स्वस्य आकारं बृहत् करोति। स्पर्धया नागमातापि स्वस्य मुखोद्घाटनम् इतोपि बृहदाकारेण सम्पादयति। एवम् अत्यन्तवैशाल्येन यदा सा मुखम् उद्घाटितवती, तदुत्तरक्षणे एव अत्यन्तसूक्ष्मरूपेण आत्मनः आकृतिं सूक्ष्मीकृत्य झटिति तस्याः मुखे प्रविश्य बहिरागच्छति हनुमान्। एवं स्वस्य कार्यसाधने अत्यन्तसूक्ष्मदृष्टिं सूक्ष्मबुद्धिं च प्रदर्श्य यदा हनुमान् बहिरागतः, अत्यन्तसन्तुष्टा जाता नागमाता। स्वयं सा कथयति, अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं, समानय च वैदेहीं राघवेण महात्मना, सुखी भव महाबाहो प्रीता अस्मि तव वानर। हे वानर, इतः गत्वा वैदेहीं समानय सुखी भव इति आशीर्वचनैः तम् अनुगृह्णाति नागमाता। अयं राजसविघ्नः। इतोप्यग्रे तामसविघ्नमपि सम्मुखीकरोति हनुमान्। समुद्रोल्लङ्घनकार्ये तामसविघ्नरूपेण आगच्छति सिंहिका इति छायाग्राही। सिंहिकायाः एषा शक्तिर्वर्तते स्म, यत्र यदि सा कस्यचन वस्तुनः छायां गृह्णीयात् तर्हि तद्वस्तुः अथवा स जनः अथवा स जन्तुः अग्रे गन्तुं न पारयेत्। तादृशी शक्तिः अस्ति अस्याः समीपे। एवमधुना हनुमान् आकाशमार्गे गच्छन् वर्तते। तस्य छाया समुद्रे पतति। तां छायां गृह्णाति सिंहिका। अनेन यद्यपि अग्रे गन्तुं प्रयतते हनुमान्, तथापि पुरोगतिर्न भवति तस्य। इदं ज्ञात्वा हनुमान् परितः आकाशे सर्वत्र पश्यति, तत्र तु किमपि न वर्तते। यदा स्वदृष्टिं भूमौ पातयति, तदानीं तेन अवगतं यत् सिंहिका इति काचित् राक्षस्या स्वछाया गृहीता वर्तते इति।
क्वासि गन्ता महाकाय क्षुधितया ममेप्सितः भक्षः प्रीणय मे देहं चिरम् आहारवर्जितं मम देहं बहुकालात् बुभुक्षितास्म्यहं क्षुद्बाधया परितपामि। अधुना अत्र आगतवान् वर्तते भवान्, भवन्तमहं भक्षयिष्यामि, कुत्र गन्तुं प्रवर्तते इति प्रश्नं करोति। एषा अपि स्वमुखोद्घाटनं बृहदाकाररूपेण करोति। तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे, न च मां साधु बुबुधे मम वा विकृतं कृतं। ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्याः हृदयमादाय प्रपतामि नभस्थलं। सा विसृष्टभुजा भीमपपात लवणाम्भसि मया पर्वतसङ्काशात् निकृत्तहृदया सती। तया सह युद्धं कृत्वा तां विजित्य अग्रे गतवानहम् इति कथयितुम् इच्छति हनुमान्। आकाशात् भीमाकाररूपेण तस्याः भूमौ अर्थात् समुद्रे विद्यमानां ताम् अर्थात् तस्याः उपरि निपतितवानहं नभस्थलम् आकाशम्। सा विसृष्टभुजा भीमा पपात लवणाम्भसि। लवणाम्भसि समुद्रे मम प्रहारेण बाधाम् असहमाना सती समुद्रे पतिता सा इति तस्याः सिंहिकायाः पतनं तेन तस्याः अन्तः जातः इति तृतीयं विघ्नं सम्मुखीकृत्य अहं लङ्कायाः अपरं तीरं प्राप्तवान् इति विवृणोति हनुमान्। कार्यसिद्धौ बाधकाः बहवो भवन्ति। ते स्थूलस्तरे त्रिविधाः भवितुमर्हन्ति इति शिष्टानां मतं। सात्विकाः, राजसाः, तामसाः इति। सात्विकविघ्नः अर्थात् अस्माकं फलप्राप्तौ अनवधानताकारणतः वा कदाचित् साधकस्य कार्यप्रवृत्तेः अज्ञानकारणादपि अस्माकं शुभं सौख्यञ्च काङ्क्षमाणैः बन्धुजनैरेव जनिताः भवन्ति सात्विकविघ्नाः। यदि ते अस्माकं प्रवृत्तिम् अपेक्षितकर्मफलञ्च जानन्ति तदा ते अस्मन्मार्गात् अपसरन्ति च। उदाहरणरूपेण कालाभावकारणतः बहिर्गन्तुमुद्युक्ता वयं गृहकार्येषु शीघ्रगत्या प्रवर्तयामः, तदा माता कथयति भुङ्क्त्वा गच्छ इति। तत्र अस्माकं कर्मस्य विलम्बो जायते भोजनक्रियया इति अजानन्ति। अपि च पुत्रः रिक्तोदरः बहिर्गच्छेत् तर्हि सः बुभुक्षया पीडितो भवेत् इति धिया माता एवं परामृशति। द्वितीयः प्रकारः राजसरूपः। अत्र स्पर्धा दृश्यते। यानेषु गमनावसरे मार्गे केचन एवं भवन्ति, ते आत्मानं यदि कश्चन अतिक्रम्य गच्छति ते कदापि न सहन्ते। साधकः यदृच्छयापि यदि तादृशजनम् अतिक्रम्य गच्छति तर्हि ते ततोपि वेगेन अस्मान् अतिक्रम्य गच्छन्तो भवन्ति, अस्माकं वेगेन गन्तुं च प्रेरयन्ति। अयं विघ्नः स्पर्धारूपः। एतादृशविघ्नानां सम्मुखीकरणं मार्गान्तरमन्विष्य गमनम् इत्येव। यत्र प्रतिबन्धकाः साधकं न पश्येयुः तथा तस्मात् स्थानात् गमनं वरम्। तृतीयप्रत्यूहः तामसरूपः। तत्र अस्माकं कार्ये वा तत्र फले वा विघ्नजनकानाम् आसक्तिर्न भवति। ते स्वेच्छया स्वस्य मनोरथं प्रसारयन्तः साधकस्य मार्गं प्रतिरुध्नन्ति। एतादृशविघ्नानां नाशः स्वयं कृत्वैव
अग्रे गच्छेत् साधकः इति हनुमतः सागरोल्लङ्घनवृत्तान्तात् अस्माभिः अवगन्तुं शक्यते। समुद्रलङ्घनाय यदा प्रवृत्तं तदानीं तस्य आकारः स्वरूपम् अत्यन्तबृहदाकारम् आसीत्। अधुना लङ्कायां प्रवेशः प्राप्तव्यः, अतः अत्र स्वस्य शरीरस्य कायस्य परिवर्तनं करोति हनुमान्। वनमार्जररूपेण आत्मनः स्वरूपं परिवर्त्य लङ्कानगरप्रवेशं करोति हनुमान्। लङ्का अत्यन्तसुन्दरी नगरी। वस्तुतः कुबेराय विश्वकर्मणा उपायने कृता नगरी एषा। तत्र सर्वं पश्यन् अग्रे सरति हनुमान्। तत्रैव तेन लङ्कायाः प्रथमे एव प्राकारे लङ्किणी इति काचित् ग्रामदेवता, सा नगरप्रवेशं कुर्वन्तं बिडालरूपं हनुमन्तं पश्यति। कस्त्वं केन च कार्येण ह्यः प्राप्तो वनालय, कथयस्वेह यत्तत्त्वं यावत् प्राणाः धरन्ति ते। अत्र अवधेयं यत् हनुमान् स्वस्य रूपे न वर्तते, तथापि कस्त्वं केन च कार्येण इह प्राप्तो वनालय, वनालय इति तं सम्बोधनं करोति लङ्किणी। वनालयः अर्थात् वनमेव आलयं यस्य सः वनालयः। वस्तुतः रूढ्य कपिः इत्यर्थः। यद्यपि सः हनुमान् बिडालरूपे वर्तते, तथापि एषा तम् अभिज्ञातवती, अयं बिडालः न किन्तु कपिः इति। कथयस्व इह यत् तत्त्वं यावत् प्राणाः धरन्ति ते। यदि जीवितुमिच्छति तर्हि अत्र कुतः आगतः इति सत्यं कथय इति पृच्छति। सव्यमुष्टिप्रहारेण पराजित्य सुभैरवं प्रदोषकाले प्रविशं भीतयाहं तयोदितः। तया लङ्किण्या नगरदेवता एषा वर्तते, तां स्वमुष्टिप्रहारेण पराजित्य तां मारयति हनुमान्। तदानीं स्वस्य लङ्कानगरप्रदेशकालः उच्यते हनुमता प्रदोषकाले प्रविशम् अहम् इति। वस्तुतः दुर्मतिनामसंवत्सरे फल्गुणमासस्य शुक्लपक्षत्रयोदशी दिने हनुमान् लङ्काप्रस्थानं करोति। अत्र अयमंशोऽपि अवधेयः। यत्र रामावतारस्य कालः उक्तः तत्र स्वभानुनामसंवत्सरे रामावतारः अर्थात् रामस्य जन्म सञ्जातं वर्तते। ततः परं 32 वर्षाणाम् अनन्तरं दुर्मतिनामसंवत्सरस्य आगमनम् इति ज्योतिष्यज्ञाः कथयन्ति। अनेन लङ्कानगरप्रवेशसन्दर्भे तस्मिन् काले रामस्य आयुः 32 इति वक्तुम् अस्माभिः शक्यते। अयम् अंशोऽपि अत्र रोचकः, अतः प्रसङ्गवशादुक्तः। अस्मिन् भागे हनुमतः सागरोल्लङ्घनं, लङ्कानगरप्रवेशः इति पर्यन्तं घट्टद्वयम् अस्माभिः दृष्टम्। अग्रे सीतान्वेषणविषये अग्रिमे भागे चर्च्यते। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। स्वस्ति।